Duratya Vaita. I'm sorry, this shloka we have to learn, no? I'm sorry. Yes, Prabhuji. Hare Krishna. Hare Krishna. Sorry. So let us learn this. Hare Krishna, we are learning important verses from Srimad Bhagavatam. We are in the 7th canto, 9th chapter. Today we will start learning from 43rd verse from 9th chapter of 7th canto. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Na eva udvije para duratyaya vaitaranyāha tvat-virya gāyana mahā-amrita magna-chittaha soche tataha vimukha-chetasaha indriya-artha maya-sukhaya bharam udvahataha vimudhan. Line by line, repeat after me. Naivodvije paraduratyaya vaitaranyāha थोड़ा डिफिकल्ट श्लोका है. Each line we will repeat twice. Okay. तो पहली बार मिस्टेक हो गया तो करेक्ट दोस इन द सेकंड ट्राई. नैवोद्विजे परदुरत्यय वैतरण्याः परदुरत्यया नहीं यय है, इलॉन्गेट नहीं करना. सेकंड लाइन त्वद्वीर्य गायन महामृत मग्न चित्तः त्वद्वीर्य गायन महामृत मग्न चित्तः शोचे ततो विमुख चेतस इंद्रियार्थ शोचे ततो विमुख चेतस इंद्रियार्थ माया सुखाय भरम उद्वहतो विमूढ़ान् माया सुखाय भरम उद्वहतो विमूढ़ान्. Two lines at a time. नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्य गायन महामृत मग्न चित्तः.
नैवोद्विजे परदुरत्याय वैतरणाय वैतरणाय वीर्यगायन महामृतमग्नचित्तः शोचे ततो विमुख चेतस इंद्रियार्थ माया सुखाय भरम उद्वहतो विमूढ़ान् चेतस इंद्रियार्थ माया सुखाय वहतो विमूढान्। पूरा श्लोक। नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृत मग्नचित्तः शोचे ततो विमुख चेतस इंद्रियार्थ माया सुखाय भरम उद्वहतो विमूढ़ान्। नैवोद्विजे परदुरत्याय वैतरणाय वीर्यगायन महामृतमग्नचित्तः शोचे ततो विमुख चेतस इंद्रियार्थ माया उद्वहतो विमूढान्। ट्रांसलेशन देखेंगे। O best of the great personalities, I am not at all afraid of the material existence, for wherever I stay, I am fully absorbed in thoughts of your glories and activities. My concern is only for the fools and rascals who are making elaborate plans for material happiness and maintaining their families, societies, and countries. I am simply concerned with love for them. When Prabhupada is translating such shlokas, what is written in the shlokas, what, 1 minute just to show the shlokas translation once. Yes. So it doesn't mean that we should not look after the family, society, or countries, something like that. Okay. But at the cost of spiritual discipline, these are all comparatively less important. That is what he wants to tell. So our spiritual progress is to be given priority because we have taken a temporary role in these temporary bodies, living as a father or as a citizen of India or as a part of some city, etc. But we cannot forget our permanent role of being an Atma to serve the Lord. Okay, so that should not be forgotten. That is what has been stressed by the comments given here. Okay, that is the implication of this shloka also. Hare Krishna. Now we will go to the learning in the tune. Naivodvije paraduratya vaitaranyah नैवोद्विजे परदुरत्याय वैतरण्याः नैवोद्विजे परदुरत्यय वैतरण्याः नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः त्वद्वीर्यगायन महामृतमग्नचित्तः त्वद्वीर्यगायन महामृतमग्नचित्तः त्वद्वीर्यगायन महामृतमग्नचित्तः
शोचेततो विमुखचेतस इन्द्रियार्थ शोचेततो विमुखचेतस इन्द्रियार्थ शोचेततो विमुखचेतस इन्द्रियार्थ शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम उद्वहतो विमूढान् माया सुखाय वरं बुद्धान् माया सुखाय भरम उद्वहतो विमूढान् माया सुखाय वरं बुद्वहतो विमूढान्. Two lines at a time. नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः नैवोद्विजे परदुरत्याय वैतराण्या तद्वीर्यगायन महामृतमग्नचित्ता नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः नैवोद्विजे परदुरत्याय वैतराण्या तद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम उद्वहतो विमूढान् शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय वरं बुद्वहतो विमूढान् शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम उद्वहतो विमूढान् शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय वरं बुद्वहतो विमूढान्. This is in Trishtup Chandas of Bhagavad Gita. So I don't know, still many people are finding difficulty in reciting in that tune. So please practice Trishtup Chandas very well. Full shloka, listen properly and repeat. नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम उद्वहतो विमूढान् नैवोद्विजे परदुरत्यय वैतरण्या तद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय वरं बुद्वहतो विमूढान्. One more attempt. नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम उद्वहतो विमूढान् नैवोद्विजे परदुरत्याय वैतरण्या तद्वीर्यगायन महामृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ माया सुखाय वरं विमूढान्. Next verse.
7.9.44 प्रायेण देव मुनयः स्व विमुक्तिकामाः मौनं चरन्ति विजने न पर अर्थनिष्ठाः न एतान् विहाय कृपणान् विमुमुक्षे एकः न अन्यं त्वत् अस्य शरणं भ्रमतः अनुपश्ये लाइन बाय लाइन प्रायेण देव मुनय स्वविमुक्ति कामाः प्रायेण देव मुनय प्रायेण देव मुनय स्वविमुक्ति कामाः प्रायेण देव मुनय स्वविमुक्ति कामाः मौनं चरन्ति विजने न परार्थ निष्ठाः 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 नैतान् विहाय कृपणान् विमुमुक्ष एकः नैतान् विहाय कृपणान् विमुमुक्ष एकः एको लिखा है तो we are stopping there. So एकहा is the original word, root word. इसके लिए एकहा बोलना है. नैतान् विहाय कृपणान् विमुमुक्ष एकहा नैतान् विहाय कृपणान् एकः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये Two lines. प्रायेण देव मुनय स्वविमुक्ति कामाः मौनं चरन्ति विजने न परार्थ निष्ठाः प्रायेण देव मुनय स्वविमुक्ति कामाः चरन्ति विजयेन न परार्थ निष्ठाः नैतान् विहाय कृपान् माताजी wait. नैतान् विहाय कृपणान् विमुमुक्ष एकः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये नैतान् विहाय कृपणान् विमुमुक्ष एकः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये पूरा श्लोक
प्रायेण देव मुनयस्वमुक्ति कामाः मौनं चरन्ति विजने न परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एकः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्येत् प्रायेण देवमुनया मौनं चरन्ति चरन्ति विहाय कृपणान् त्वदस्य शरणं भ्रमतोऽनुपश्येत्. Translation. My dear Lord Narasimhadeva, I see that there are many saintly persons indeed, but they are interested only in their own deliverance, not caring for the big cities and towns. They go to the Himalayas or the forest to meditate with vows of silence, Mauna Vrata. They are not interested in delivering others. As for me, however, I do not wish to be liberated alone, leaving aside all these poor fools and rascals. I know that without Krishna consciousness, without taking shelter of your lotus feet, one cannot be happy. Therefore, I wish to bring them back to shelter at your lotus feet. Hare Krishna. Let us learn in that tune. प्रायेण देव मुनय स्वमुक्ति कामा स्वविमुक्ति कामाः प्रायेण देव मुनयः प्रायेण देव मुनय स्वविमुक्ति कामाः प्रायेण देव मुनयः मौनं चरन्ति विजनेन परार्थनिष्ठाः मौनं चरन्ति विजनेन परार्थनिष्ठाः मौनं चरन्ति विजने न परार्थनिष्ठाः मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एकः नैतान् विहाय कृपणान् नैतान् विहाय कृपणान् विमुमुक्ष एकः नैतान् विहाय कृपणान् नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्येत् नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्येत् Two lines. प्रायेण देव मुनय स्वविमुक्ति कामाः मौनं चरन्ति विजने न परार्थनिष्ठाः प्रायेण देव मुनय स्वविमुक्ति कामाः मौनं चरन्ति विजने न परार्थनिष्ठाः प्रायेण देव मुनयः
चरन्ति विजनेन परार्थनिष्ठा नैतान् विहाय कृपणान् विमुमुक्षये कः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये नैनं तदस्य शरणं नैतान् विहाय कृपणान् विमुमुक्षये कः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये शरणं भ्रमतो पूरा श्लोक प्रायेण देवमुनयस्व विमुक्तिकामाः मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये कः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये प्रायेण चरन्ति विजनेन विहाय नैनं त्वदस्य शरणं भ्रमतोऽनुपश्ये प्रायेण देवमुनयस्व विमुक्तिकामाः मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये कः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये चरन्ति विजनेन शान्तिहाय तान् विमुमुक्षये आज सीखा हुआ दोनों श्लोक का एक बार मेरे से पारायण होगा, सिर्फ सुनना। 7.9.43 नैवोद्विजे परदुरत्यय वैतरण्याः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचे ततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरम् उद्वहतो विमूढान् 7.9.44 प्रायेण देवमुनयस्व विमुक्तिकामाः मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये कः नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये Repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण कृष्ण हरे हरे Hare Rama, Hare Rama, हरे राम हरे राम Rama Rama, Hare Hare. राम राम